रविणं च भद्रवरिष्ठेन परिविपालयन्ता उभादिग्गधन्नवरादेन परागुम्यः यक्षच्च विप्रयच्च नो विप्रो दोदः परिष्कृतः नभन्ता उन्यते समे इन्द्राविष्णो गिरिगुं सततेक्ताये भक्तास्तां पर्यवासिते एताप्यक्षरमव्यक्तं देशाङ्के योगविक्तमाः श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासिते श्रद्धया परियोपेताः ते मे युक्ता तमामताः एतक्षरमनिर्देश्यम् अव्यक्तं पर्यवासिते सर्वत्र गमचिन्त्यं च घोटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि सर्वत्र गमचिन्त्यं च कूटस्थचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः भवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येन उपासते तेषामहं समुद्धता मयि बुद्धिं निवेशय निवदिष्यसि मया अत ऊर्ध्वं न संशयः अत चित्तोऽसि मयि स्थिरम् अभ्यासयोगेन अपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। जय श्री कृष्ण। संतुष्ट सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः क्लेशोऽधिकतरस्तेषाम् अव्यक्ता सत्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियं ग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामे अव्यक्ता हि दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्तो उपासते तेषामहं समुद्धता मुक्तिसंसारसागरात् भवामि चिरात्मार्था मय्यावेशितचेतसाम् मय्येव मनः तथयुक्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तं धनञ्जय अभ्यासेऽपि समर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदपि शक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागः ततः कुर्यादात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततयोगी यदात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः यस्मान्नोद्विजते लोको लोकान्नोद्विजते जयः हर्षामर्षभयोद्वेगैः मुक्तो यस्य च मे प्रियः अनपेक्षितदक्षः उदासीनो गतव्यथः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् यः स मे प्रियः समशत्रो च मित्रे च तथा मानावमानयोः शीतोष्णसुखदुःखेषु समस्तङ्गमवर्जितः तुल्यनिन्दास्तिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः ये तु धन्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तास्ते देव मे प्रियाः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम 12अध्यायः। कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात्
మైత్రః కరుణ ఏవ చ నిర్మమో నిరహంకారః సమదుఃఖ సుఖః క్షమీ సంతుష్టః సతతం యోగి యతాత్మా దృఢ నిశ్చయః మయ్యర్పితమనో. సీనియర్స్ ఫస్ట్ ఎవరు చెప్పినా సిహెచ్ వైష్ణవి 86 మార్కులు వచ్చాక అమ్మాయికి 85 ఒక్క మార్కు తెలంగాణ రెండో స్థానం శర్మ యాదవ్ శర్మ స్మాల్ స్నాక్స్ 5వ తరగతి ఎంఆర్ చక్రలక్ష్మి రామ్మ కే భా అలాగోనండి. వల్లభాయ నమః. శ్రీ రుక్మిణి సత్యభామ సమేత శ్రీ వేణుగోపాల స్వామివారికి పాదపద్మాలకు నమస్కారం చేస్తూ 11వ తారీఖు గీతా జయంతి సందర్భముగా ఈరోజు